नमः जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु पिशाचाः एते भूभारकाः एतेषामवरोधेन ब्रह्मकर्मसमारभे ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनाः ओं तपः ओं सत्यं होमापोज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरां मम उपात्ता मम अनुकोंडि उपात्ता समस्ता दुर्दक्षय द्वारा श्री परमेश्वर मुद्दस्या श्री परमेश्वर प्रीत्यर्थम शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णाज्ञा प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतपराः कल्पे वैवस्वतमन्वन्तरे कलिगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोह दक्षिणदिग्भागे श्रीशैलस्य नैऋत्यप्रदेशे कृष्णा कावेर्योः मध्यदेशे महानन्दी सुरक्षेत्रे महानन्दी स्वामी दिव्यचरणधनुधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन प्रभवादषष्ठसंवत्सराणां मध्ये स्वस्य श्री विश्वावसुनामसंवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे षष्ठ्यां वासरः वासरस्तु भृगुवासरयुक्तायां शुभनक्षत्रशुभयोगशुभकरणे मङ्गलविषयधर्मशिष्टायां हस्यां शुभतिथौ श्रीमान् श्रीमतः गोत्रं जपणिमिति अनन्तकुलगोत्रोद्भवस्य महेश्वरगुप्ता नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य वृश्चिकराशौ जातस्य विजयश्रीनाम्न्याः उत्तरा नक्षत्रे जातस्य तनिष्का नाम्न्याः विशाखा नक्षत्रे जातायाः कीर्तन नामधेयस्य पुनर्वसु नक्षत्रे जातस्य सह कुटुम्बस्य आयुष्याभिवृद्ध्यर्थं श्रीमान् श्रीमतः शुक्राचार्युलगोत्रोद्भवस्य रवीन्द्रनामधेयस्य सुभाषिणी नाम्न्याः नागसायिनाथनामधेयस्य सत्यश्रीनाम्न्याः सह कुटुम्बस्य आयुष्याभिवृद्ध्यर्थं पलकंడి నేను చెప్పేది मम अस्माकं सहकुटुम्बानां संपूर्ण क्षेम स्थैर्य धैर्य विजय अभय आयुष्य आरोग्य आनंद ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ फलसिद्ध्यर्थं मम जातकवशात् गोचार वशात् ये ये ग्रहाः अरिष्ट स्थानेषु स्थिताः तैस्तैः क्रियमाण करिष्यमाण वर्तमान वर्तिष्यमान सूचित आगामी सकल दुष्ट अरिष्ट परिहार द्वारा सततं शुभ आनुकूल्यता फलसिद्ध्यर्थं सर्वारिष्ट शान्त्यर्थं मम सर्वा आपतो शांतिपूर्वक दीर्घायुः विपुलधन अनेक पुत्रपौत्रादि अविच्छिन्न संपत्तिवृद्धि स्थिरलक्ष्मी कीर्तिलाभ शत्रु पराजय सर्वाभीष्ट फलसिद्ध्यर्थं कामेश्वरी सहित महानंदीश्वर दिव्य अनुग्रह सिद्ध्यर्थं यथाशक्ति महागणाधिपति सहित रुद्र सहित धन्वंतरी सहित चंडी हवनम अन्योन्य ब्राह्मण सहायेन करिष्यामः तदंगाग्निप्रतिष्ठापनं करिष्ये ओं भूर्भुवस्वरं चत्वारशृङ्गा प्रियस्य बाधाद्वेषैर्षे हप्तहस्तासो अस्याः त्रिधा बद्धो वृषभोरोरवेदमहो देवमृत्यागं आविवेशः सप्तहस्तश्चतुशृङ्गसप्तजिह्वद्विशीर्षकः त्रिपात् प्रसन्नवदनः सुखासीनः शुचिस्मृतः स्वाहां दक्षिणे पार्श्वे देवीं वामे स्वधां दधा बिभ्रद्दक्षिणहस्ते शक्तिमन्नं शुचं श्रुवं सोमनं व्यजनं वामेर्घृतपात्रं दधारयन् मेषारूढं जटाबद्धं गौरवर्णं महोजतं धूमध्वजं लोहिताक्षण्डत्वाच्च सर्वकापदम् आत्माभिमुखमासीन मेवं ध्यायेद्धुताशनं हेष हि देवप्रदुषो न सर्वाः पूर्वो हि जातस्य भगद्भे अन्तः सभिजायमानस्य जनश्यमानः प्रत्यङ्घास्तिष्ठत विश्वतोमुखः हे प्रामुखाग्ने ममाभिमुखो भवः सुमुखो भवः सुप्रसन्नो भवः वरदो भवः यथोक्तजक्वयाः विरग्रहाणः सोदकेन पारिणा प्रदक्षिणमग्निं प्रथमोक्याः अग्निमनं कृत्याः
अग्नये नमः हुतवाहाय नमः हुताशने नमः कृष्णमर्तने नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः जातवेदसे नमः तूष्टीं परिहित्य हधितेन मन्यस्वाः हनुमतेन मन्यस्वाः सरस्वतेन मन्यस्वाः देवसवितप्रसभा ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनाम भवश्रवस्तमः ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्वन्मन्नोदभिस्सेदसादनग् स्वाहा श्रीमहागणाधिपतय इदं नमः त्वं भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः स्तुष्टवागंसस्तनोभिः व्यसेमदेवहितं यदायुः स्वस्ति न इन्द्रवृद्धश्रवाः स्वस्ति नः पूषा विष्णुवेदाः स्वस्ति नस्तार्क्ष अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातुः ఓం శాంతి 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 ఓం కర్పూరం పెట్టి వెలిగించు కరుగుతుంది ఓం లం నమస్తే గణపతయే త్వమేవ ప్రత్యక్షం తత్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి त्वमेवं सर्वं खल्विदं ब्रह्मासि स्वाहा त्वं साक्षादात्मासि नित्यं हरतं भच्मे सत्यं भच्मे हवत्वं मां हवभक्तारं हवश्रोतारं हवदातारं हवधातारं हवानोजानमवशिष्यं स्वाहा हवपश्चात्ताद् हवपुरस्ताद् हवोत्तरात्ताद् हवजोध्वार्ताद् हवदक्षिणात्ताद् हवजोध्वार्ताद् हवाधरात्ताद् सर्वतो मां बाहि बाहि समन्तात् स्वाहा भवाङ्महेस्त्वं जन्मयः भवानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदं त्वत्तो राजते सर्वं जगदं त्वत्तस्तिष्ठति सर्वं जगदं त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः स्वाहा त्वं चत्वारि वाक्परिमितावधानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं स्वाहा त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं स्वाहा त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूद्भवस्व परं स्वाहा घनादेहेन पूर्वमत्यार्यवर्णादेहेन स्तदनन्तरं हनस्वारः परतरः हर्धेन्दलजतं थारेरर्धः हेतत्वमनस्वरूपं हकारः पूर्वरूपं हकारो मध्यमरूपं हनुस्वारस्याञ्जरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सकंहितासन्धे शेषा गणेशविद्याः गणकर्षे ऋतुर्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात् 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 स्वाहा ఓం ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వతరం మే భ్రమాణహే స్వాహా ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వతరం మే భ్రమాణహే స్వాహా ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వతరం మే భ్రమాణహే స్వాహా ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వతరం మే భ్రమాణహే స్వాహా ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వతరం మే భ్రమాణహే స్వాహా ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వతరం మే భ్రమాణహే స్వాహా
ओं ह्रीं ह्रीं क्लीं ग्लौं गणपतये प्रवर्त सर्वधर्मे वशमानये स्वाहा ओं ह्रीं ह्रीं क्लीं ग्लौं गणपतये प्रवर्त सर्वधर्मे वशमानये स्वाहा ओं ह्रीं ह्रीं क्लीं ग्लौं गणपतये प्रवर्त सर्वधर्मे वशमानये स्वाहा ओं एतत् सर्वशीर्षं योधीते स ब्रह्मभोजाय कल्पते स सर्वतः स सर्वविघ्नैर्न बाध्यते स पञ्चमहापादकोपपादकाः आत्ममुच्यते सायमधेयानो दिवसकृतं पापन्नाशयते प्रातरधेयानो रात्रिकृतं पापन्नाशयते सायं प्रातःप्रयुञ्जानो पापो भवते धर्मार्थकाममोक्षं च विन्दते इदमधर्मशीर्षमशिष्याय न धेयं यो यदुमाहादास्यते स पापीयान् भवते सहस्रावर्तनाद्यन्यङ्गां वधेते दन्तमनेन साधयेत् अनेन गणपतिमभिषञ्जते सवाङ्मे भवते चतुर्थ्यामनुष्ठं जपते सविद्यावान् भवते समेधावान् भवते यो मोदकसहस्रेण यजते सवाञ्छितफलमवाप्नोति यस्समिद्भिर्यजते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवच्चस्वे भवते सूर्यग्रहे महानद्यां प्रतिमासन्नथो वाजित्वा सिद्धमन्त्रो भवते महाविघ्नाः प्रमुच्यते महादोषाः प्रमुच्यते महापापाः प्रमुच्यते महाप्रत्यपायाः प्रमुच्यते स सर्वविद्भवते एवं वेद श्रीमहागणाधिपतय इदन्न मम లోపలికి హోమం చేసుకుంటాం కూర్చోండి అట్లా శ్రీ మహాగణాధిపతయ ఇదన్న మమ పూర్వోక్తేవంగన విశేషణ విశిష్టాయాం స్యాం సుమతథో శ్రీమాన్ సుమత గోత్రం చెప్పండి ఆత్రేయసు గోత్రోద్భవస్సు సూర్యప్రకాశనామధే యజమానస్సు ధర్మపత్న్యాః దేవసేనానామ్యాః యజమానస్సు కుమారస్య లక్ష్మీ నరసింహ సత్యదేవనామధేయస్య దుర్గాప్రసాదనామధేయస్య శివకుమారీ నామ్యాః తమిళపాల గోత్రోద్భవస్య చంద్రకాంతనామధేయస్య ప్రతీక్ నామధేయస్య నవనీత నామధేయస్య మీనాక్షి నామ్యాః బన్సాల గోత్రోద్భవస్య సహ కుటుంబస్య ఆయుష్కాభివృద్ధ్యర్థం కామేశ్వరే పరమేశ్వరే సర్వమంగళాదేవత కాశీ గోత్రోద్భవస్య విమలరాజనామధేయస్య సహ కుటుంబస్య ఆయుష్యాభివృద్ధ్యర్థం కామేశ్వరే పరమేశ్వరే సర్వమంగళాదేవత సంపూర్ణ అనుగ్రహ ప్రసాద ఫలసిద్ధ్యర్థం యథాశక్తి చండీ హవనాఖ్యం కర్మ కరిష్యే ఓం తదంగః रुद्रहवनं करिष्ये ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यपौतवधैषभे नमः नमस्ते स्तधन्वने बाहुभ्यामतते नमः स्वाहा या देहि शिवतमाजिवं बभूवते धनुः शिवासनव्या यातपतया नो रुद्रमणये स्वाहा या ते रुद्रशपातनो रघोरापापकाशिनी तया नस्तनवाचन्तमयागृशन्ताभिजागचैः स्वाहा यामिषं गृशन्तहस्ते बिभर्ष्कस्तभे शिवाङ्गिरत्रताङ्गुरमाहिकं ते पुरुषं जगत् स्वाहा शिवेन वचसा त्वागृशाच्छापदामरे यथा न सर्वमज्जगदेक्षकं समनासत्स्वाहा अध्यवोदशभक्ताः प्रथमो देव्याभिषक अहेगस्य सर्वां जह्मयं सर्वाः स्यादधान्यस्वाहा हसवयस्ताम्रो अर्णवदमुखसुमङ्गलः हेटेमाग्नद्राभितो दक्षश्रुताः सहस्रशोभेषाङ्घेरयेमहे स्वाहा हसव्योपतर्पथिनेरग्रीभविलोहितः उतैनं गोपादर्शन्नदर्शन्नदहार्यः उतैनं विश्वाभूतान् सृष्टोमृणयादन स्वाहा नमोऽस्तनेरग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य हत्वानोऽहं तेभ्यः करन्नमस्वाहा भ्रमं च धन्वनस्मभयोरार्तिहोर्ज्यः यासुधेहस्तेषभप्रादा भगवो भस्वाहा अवदत्यथनुत्तकं सहस्राक्षयते हृदे तिथिर्यानां मुखाशवोरस्मना भवस्वाहा विज्यन्धनः कपर्दिनोऽभिचल्यमाणभागं कुतः हनेषुन्नस्येषु आभरस्सुनिषङ्गधिस्वा
स्वाहा ध्याते हेतुर्मे षट्टमहस्ते बभूवते धनः तयास्मान् विश्वतस्वमेक्षणा परभज स्वाहा नमस्ते स्वायुधायानादताय धृष्टमे उभाभ्यापतते नमो बाहुभ्यान्दवधन्वनः स्वाहा फलिते धन्वनः हितरस्मान्वनक्ति विश्वतः हथो यैषधिस्त्ववारे स्पुन्निधे हितं स्वाहा शम्भवे नमः नमो हिरण्यबाहवे धेनान्ये दिशाञ्जपतशैरपत् स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतशैरपत् स्वाहा नमस्तस्मिञ्जराहित्पशेपते पथेनां पतशैरपत् स्वाहा नमो वृक्षचारिभिं याधनेन्नानां पतशैरपत् स्वाहा नमो हरिकेशार्योपभीतने पुष्टानां पतशैरपत् स्वाहा नमो भवस्य हेत्य जगतां पतशैरपत् स्वाहा नमो रुद्राय तथा विनः क्षेत्राणां पतशैरपत् स्वाहा नमः सूतायां चायवनानां पतशैरपत् स्वाहा नमो रोहिताय स्तपतये वृक्षाणां पतशैरपत् स्वाहा नमो मन्त्रणे मार्जाय कक्षाणां पतशैरपत् स्वाहा नमो भवन्तये वारिवस्कृताय विषधीनां पतशैरपत् स्वाहा नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतशैरपत् स्वाहा नमः कृत्स्नभेदाय धावते आत्मनां पतशैरपत् स्वाहा नमः स्वहमानायन व्याधनीनां पतशैरपत् स्वाहा नमः ककुभायन शङ्कणे शैरानां पतशैरपत् स्वाहा नमो ऋषङ्कणे धमते तस्कराणां पतशैरपत् स्वाहा वञ्चते प्रवञ्चते स्थायुनां पतशैरपत् स्वाहा नमो ऋषैर्वे व्रजरायारण्यानां पतशैरपत् स्वाहा नमस्रुगाभिभ्यो जिघाग्निदां पतशैरपत् स्वाहा नमो शमुत्थानक्तञ्जरद्भ्यः प्रकृन्दानां पतशैरपत् स्वाहा नमः उष्णेजने गिरिजराय गिरञ्जानां पतशैरपत् स्वाहा नमः शमुत्थातन्भाविभ्यश्च वारपत् स्वाहा नमातन्वानेभ्यः प्रददधानेभ्यश्च वारपत् स्वाहा नमः आयच्छद्भ्यावसृजद्भ्यश्च वारपत् स्वाहा नमः आस्कद्भ्याविद्युद्भ्यश्च वारपत् स्वाहा नमः आसीनेभ्यश्च यानेभ्यश्च वारपत् स्वाहा नमस्पपद्भ्यो जाग्रद्भ्यश्च वारपत् स्वाहा नमस्तिष्ठद्भ्यो दापद्भ्यश्च वारपत् स्वाहा नमः सभाभ्यः सभापतिभ्यश्च वारपत् स्वाहा नमः स्वेभ्यो स्वपतिभ्यश्च वारपत् स्वाहा नमः व्याधिनेभ्यो विध्यन्तेभ्यश्च वारपत् स्वाहा नमो गणाभ्यः शृङ्गतेभ्यश्च वारपत् स्वाहा नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वारपत् स्वाहा नमः व्रातेभ्यो व्रातपतिभ्यश्च वारपत् स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वारपत् स्वाहा नमः विरूपेभ्यो स्वरूपेभ्यश्च वारपत् स्वाहा नमो महद्भ्यः क्षुल्लकेभ्यश्च वारपत् स्वाहा नमो रथेभ्यो रथेभ्यश्च वारपत् स्वाहा नमो रथेभ्यो रथोदिभ्यश्च वारपत् स्वाहा नमः सेनाभ्यश्च सेनानिभ्यश्च वारपत् स्वाहा नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वारपत् स्वाहा नमस्तक्षभ्यो रथकारेभ्यश्च वारपत् स्वाहा नमः कुलालेभ्यः कन्मारेभ्यश्च वारपत् स्वाहा नमः पुञ्जिष्टेभ्यो रजादेभ्यश्च वारपत् स्वाहा नमः हिजगृद्भ्यादन्भगद्भ्यश्च वारपत् स्वाहा नमः मृगेभ्यश्च वारपत् स्वाहा नमः स्वभ्यश्वपतिभ्यश्च वारपत् स्वाहा नमः भवाय च रुद्राय च स्वाहा नमः शर्वाय च पशुपतये च स्वाहा नमो नीलग्रीवाय च सिद्धकण्ठाय च स्वाहा नमः कपर्दिने जप्युक्तकेशाय च स्वाहा नमः सहस्राक्षाय च तदधन्वने च स्वाहा नमः गिरिशाय च विष्टाय च स्वाहा नमः मेढुष्टमाय च पदे च स्वाहा नमः ह्रस्वाय च वामनाय च स्वाहा नमः बृहदय च वर्षे च स्वाहा नमः वृद्धाय च संवर्धनाय च स्वाहा नमः अग्र्याय च प्रथमाय च स्वाहा नमः आठवेराजराय च स्वाहा नमः शीघ्रियाय च जीभ्याय च स्वाहा नमः वौर्म्याय च वस्तुन्याय च स्वाहा नमः स्रोतस्याय च दीप्याय च स्वाहा नमः ज्येष्ठाय च कनिष्ठाय च स्वाहा नमः पूर्वजाय च व्रजाय च स्वाहा नमः मध्यमाय च प्रगल्भाय च स्वाहा नमो जघन्याय च बुद्ध्याय च स्वाहा नमः शोभ्याय च प्रसर्याय च स्वाहा नमो याम्याय च क्षेम्याय च स्वाहा नमो हृपर्याय च खल्याय च स्वाहा नमः श्लोक्याय च अवधान्याय च स्वाहा नमः वन्याय च कक्ष्याय च स्वाहा नमः श्रवाय च प्रतिश्रवाय च स्वाहा नमः आढुजेनाय च श्रद्धाय च स्वाहा नमः शूराय च वृन्दते च स्वाहा नमः वर्मिने च वरोधने च स्वाहा नमः बिल्मिने च कवचने च स्वाहा नमः श्रुताय च श्रुतसेनाय च स्वाहा नमः दुन्दुभ्याय च हरण्याय च स्वाहा नमः धुत्समे च प्रमृषाय च स्वाहा नमः धूताय च प्रहिताय च स्वाहा नमो निषङ्गने च षधमते च स्वाहा नमस्तीक्ष्णे च वेदायधने च स्वाहा नमः स्वायुधाय च धन्वने च स्वाहा नमः श्रुत्याय च पथ्याय च स्वाहा नमः काट्याय च नेप्याय च स्वाहा नमः सोद्याय च सरस्याय च स्वाहा नमो नाद्याय च वैरन्ताय च स्वाहा नमः कूप्याय च भट्याय च स्वाहा नमः वर्ष्याय च वर्ष्याय च स्वाहा नमः मेघ्याय च वन्ध्यत्याय च स्वाहा नमः इन्द्रियाय च तप्याय च स्वाहा नमः वात्याय च रेश्म्याय च स्वाहा नमः वास्तव्याय च वास्तवाय च स्वाहा नमः सोमाय च रुद्राय च स्वाहा नमस्ताम्राय च अरुणाय च स्वाहा नमः शङ्गाय च पशुपतये च स्वाहा नमः उग्राय च भीमाय च स्वाहा नमः अग्रेवधाय च दूरेवधाय च स्वाहा नमः हन्त्रे च हनये च स्वाहा नमः क्षेभ्यो हरिकेशेभ्यः स्वाहा नमस्ताराय स्वाहा नमः शम्भवे रमणोभवे च स्वाहा नमः शङ्कराय च मयस्कराय च स्वाहा नमः शिवाय च जपतराय च स्वाहा
नमस्तीर्थ्याय च कूल्याय च स्वाहा नमः पार्याय च भार्याय च स्वाहा नमः प्रतरणाय चोत्रणाय च स्वाहा नमः धार्याय च लाद्याय च स्वाहा नमः शिष्प्याय च भैन्याय च स्वाहा नमः गत्याय च प्रभाक्याय च स्वाहा नमः हिरण्याय च प्रपथ्याय च स्वाहा नमः किगंधलाय च क्षयनाय च स्वाहा नमः कवर्धने च बलसे च स्वाहा नमः गोष्ठ्याय च गृह्याय च स्वाहा नमः स्तल्प्याय च गेक्याय च स्वाहा नमः काट्याय च करेष्टाय च स्वाहा नमः हृदयाय च निर्भेष्याय च स्वाहा नमः पागंधव्याय च रथस्याय च स्वाहा नमः शुष्क्याय च हरित्याय च स्वाहा नमः लोप्याय च लोप्याय च स्वाहा नमः भोर्व्याय च सौर्व्याय च स्वाहा नमः पन्याय च पन्नहृद्याय च स्वाहा नमः भगरमानाय च भिक्षते च स्वाहा नमः आख्यते च प्रख्यते च स्वाहा नमः वक्रिकेभ्यो देवानां हृदयेभ्यः स्वाहा नमः विक्षेणकेभ्यो देवानां हृदयेभ्यः स्वाहा नमः वचन्मत्केभ्यो देवानां हृदयेभ्यः स्वाहा नमः निर्हतेभ्यो देवानां हृदयेभ्यः स्वाहा नमः अमीवत्केभ्यो देवानां हृदयेभ्यः स्वाहा द्राभे अन्धसत्पदे दरिद्रनिर्णोहिता हेषां वृषाणां हेषां पशूनां माभेर्मारोम हेषां किञ्चनामवत्साहा यातेर्त्रिशिवादनो शिवा विश्वाह भैरजिः शिवारुद्रस्य भैरजे दयानो वृणसेवसे स्वाहा शिवाग्नभद्राय तपसेकप्रदनेः क्षयद्वीराय प्रभरामहे मतिं यथा नः समसत्विपदे चतुष्पदे पुष्पं पुष्टङ्ग्रामे स्वेनातर्ग स्वाहा मृडानोर्धरोतभामे स्कृतक्षयद्वीराय नमसा विधेमतेः यच्छञ्जय समनराय देविता ददस्यापदवरुद्रप्रणीतो स्वाहा मानो महान्तपदमानोर्भगं मानवक्षन्तपदमानवक्षतः मानवधे पुत्रं मातमातरं प्रियामानस्तनवार्द्ररेरस स्वाहा मानस्तोकेतन हेमानाय शमानो गोषमानो स्वे शरीरशः वीरान्मानोर्द्रभामितोपधेरः विष्णुं तवनमसा विधेमते स्वाहा हारात्ये गोघ्नमतपोरशक्ने क्षयद्वीराय सुम्नमस्मेते रक्षाजनाधिजदेव लोक्यधाजनश्रमे छन्दपरः स्वाहा सुहश्रुतङ्गत्वसतं जवानं मृगन्नभेमोपहत्नमग्नो राजरत्रेर्द्रस्तवानहन्यन्ते स्वनो बन्धुसेनाः स्वाहा हरुणरुद्रस्य हेतर्वणक्तरुत्वेषस्सु धर्मदरघाजोः हवस्थिरामघवद्भिस्तनुष्मेभ्यस्तोकायतनजाय वृणयः स्वाहा मेढुष्टमजपतमजमानस्मना भवः परमे वृक्षाय धन्यधाय कीर्तं वचानः जर्पनागम्यप्रदागैः स्वाहा विगिरिधविलोहितनमस्तेऽस्तु भगवः ह्यास्ते सहस्रगणहेतयः न्यमस्मन्नो बन्धुता स्वाहा सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः प्राचीनामघाकृति स्वाहा सहस्राणि सहस्रजोयरुद्रादिभूम्याः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा अस्मिन् महत्यन्नवेन्द्रख्ये भवाधि तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा नीलग्रीवास्यकण्ठाः शर्वाधाक्षमादराः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा नीलग्रीवास्यकण्ठादिवगन्धद्रापुष्यताः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा हे वृक्षेषु स्मिञ्जरा नीलग्रीवाविलोहिताः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा ये भूतानामधिपतयोषकारकवर्धनः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा येऽन्येषु पात्रेषुपतोजनान् तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा ये पथाम्बद्रकेलवृथा विविधः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा ये तीर्थान् प्रचरन्ध्रगावन्धोनशङ्गिनः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा हे हेतामन्दस्य भूयाङ्घस्य दिशोर्द्राविधस्तरेः तेषाङ्घाश्रयोधनमधन्वार्धन्मसि स्वाहा नमोर्द्रेभ्यो रे पृथिव्यां येषामन्नमटपस्तेभ्यो दशप्राजेर्दशदक्षिणाः दशप्रदेशेर्दशोदयेर्दशोर्ध्वास्तेभ्यो रभस्ते रामणयन्ततेन् विष्णोश्चनाद्वेषितं वो जिम्भे तथा विस्वाहा नमोर्द्रेभ्यो येन्दरिक्षे येषां बाधैरभस्तेभ्यो दशप्राजेर्दशदक्षिणाः दशप्रदेशेर्दशोदयेर्दशोर्ध्वास्तेभ्यो रभस्ते रामणयन्ततेन् विष्णोश्चनाद्वेषितं वो जिम्भे तथा विस्वाहा नमोर्द्रेभ्यो ये दिवेशां वृषभस्तेभ्यो दशप्राचेर्दशदक्षिणः दशप्रदेशेर्दशोदयेर्दशोर्ध्वास्तेभ्यो नमस्ते नामणयन्ततेन् विष्णोश्चनाद्वेषितं वो जिम्भे तथा विस्वाहा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनान् मृत्योर्मुक्षैर्वामृतात् स्वाहा यो रुद्रो अग्नो यो अप्सेवोषधेषु यो रुद्रो विश्वाभवनाभिवेट तस्मै रुद्राय नमोऽस्तु स्वाहा एते सहस्रमेतं वाषा मृत्योमृत्यायन्तवे तान्यज्ञस्य मारजा सर्वानवे यजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरुद्रो माभिशान्तकः तेनान्येनाप्याय स्वाहा नमोर्द्राय विष्णवे मृत्युर्मे पाहि स्वाहा यजमानस्य सह कुटुम्बस्य सर्वापमृत्युन्नस्य त्वायर्वर्धतां दीर्घमायुः अग्नाविष्णोषोषसे मावृधन्दवाङ्गिरः निम्नेर्वाजे भ्रागतज्ञ स्वाहा वाजस्य मे प्रथमस्य मे प्रेतस्य मे प्रसिद्धस्य मे धैतस्य मे कृतस्य मे स्वरस्य मे श्लोकस्य मे श्रावस्य मे श्रुतस्य
ज्योतिषमे ज्योतिषमे शुभस्मे प्राणस्मे पारस्मे ज्ञानस्मे सुस्मे चित्तंचमे आधीतंचमे वाक्यमे मनस्मे चक्षुस्मे श्रोत्रंचमे दक्षस्मे बलंचमे ओजस्मे सहस्रमायुष्मे धराजमहात्माजमे धनोष्टमे तन्मजमे ब्रह्मजमे अहंगारजमे स्थानजमे प्रोगमजमे श्रीराजमे स्वाहा ज्येष्ठ्यंजमाधिपत्यंजमे मन्यस्मे भावस्मे मस्मे भत्मे जयमाजमे महिमाजमे ब्रह्माजमे प्रथमाजमे वर्ष्माजमे द्राघयाजमे वृद्धंजमे वृद्धस्मे रत्यंजमे श्रद्धाजमे जगत्जमे धरंजमे वधत्जमे त्रिशस्मे क्रीडाजमे मोदस्मे जातंजमे जनुष्यमानंजमे सूक्तंजमे सुकृतंजमे भित्तंजमे वेद्यंजमे भूतंजमे भविष्यजमे जगंजमे जपतंजमे अर्धंजमे क्लुप्तंजमे क्लुप्तस्मे मतस्मे समतस्मे स्वाहा शिंजमे अमयस्मे प्रियंजमे कामस्मे कामस्मे सोमनसस्मे भद्रंजमे श्रेयस्मे वस्यस्मे जसस्मे भगस्मे द्रवणंजमे यंताजमे धर्ताजमे क्षेमस्मे धृतस्मे पुष्पंजमे महत्जमे रम्भजमे ज्ञातंजमे सोस्मे प्रसोस्मे चेरंजमे रेस्मर्थंजमे वृतंजमे खंजमे नामेजमे जीवादस्मे दीर्घायत्वंजमे निमित्रंजमे भयंजमे शुकंजमे जैनंजमे ढोराजमे सुदंजमे स्वाहा ऊर्चमे सुनदाजमे वजस्मे रथस्मे कृतंजमे मधस्मे रक्तस्मे जमेदस्मे गृहस्मे वृष्टस्मे जैत्रंजमे उद्भित्यंजमे रयस्मे रायस्मे पुष्टंजमे पुष्टिस्मे विभुजमे प्रभुजमे भुजमे भोजस्मे बोनंजमे बोनदरंजमे क्षितस्मे खूजवास्मे नंजमे खिचमे व्रीहस्मे जवास्मे माझास्मे दलास्मे मुद्गास्मे खल्वास्मे गोधूमास्मे मसुरास्मे प्रेंगवस्मे नमस्मे श्यामागास्मे निवारास्मे स्वाहा हस्माजमे मृतगाजमे ग्रयस्मे पर्वतास्मे जगदास्मे वनस्पतिस्मे रंजमे स्मे शिशंजमे तपस्मे श्यामंजमे लोहंजमे अग्निस्मे आपस्मे विरुद्धस्मे ओषधस्मे कृष्णपत्यंजमे ग्राम्यास्मे भजवारण्यास्मे यज्ञेन कल्पन्तां वित्तंजमे वित्तस्मे भूतंजमे भूतस्मे भुजस्मे भजदस्मे कर्मजमे रक्तस्मे अर्थस्मे यमस्मे दस्मे गदस्मे स्वाहा अग्निस्मेन्द्रस्मे रोपस्मेन्द्रस्मे समिदाजमेन्द्रस्मे सरस्वतीजमेन्द्रस्मे बोधाजमेन्द्रस्मे बृहस्पतिस्मेन्द्रस्मे भद्रस्मेन्द्रस्मे वरुणस्मेन्द्रस्मे त्वष्टाजमेन्द्रस्मे धाताजमेन्द्रस्मे विष्णुस्मेन्द्रस्मे श्विनोचमेन्द्रस्मे भरतस्मेन्द्रस्मे विश्वेजमे देवान्द्रस्मे पृथिवीजमेन्द्रस्मे अन्तरिक्षंजमेन्द्रस्मे द्योश्चमेन्द्रस्मे दिशस्मेन्द्रस्मे मूर्धाजमेन्द्रस्मे प्रजापतिस्मेन्द्रस्मे स्वाहा भागं धत्स्मे रस्मस्मे दाध्यस्मे देवदस्मे भागं धत्स्मेन्द्र यामस्मेन्द्रवाजवस्मे मैत्रावृणस्मे प्रस्थानस्मे चक्रस्मे मन्धेरमाग्रहेणस्मे वैश्वदेवस्मे ध्रुवस्मे वैश्वारस्मर्दग्रहास्य वेदग्राह्यास्मेन्द्राग्निस्मे वैश्वदेवस्मे मृत्पतयास्मे माहेन्द्रस्मादित्यस्मे रावित्रस्मे सारस्वतस्मे पौष्णस्मे पात्नी पदस्मे हार्योजनस्मे स्वाहा हिद्मस्मे बृहस्मे वेदिस्मे धिष्णयास्मे द्रुजस्मे रमदास्मे ग्रावानस्मे स्वरवस्मे प्रभास्मे धिजवनेजमे द्रोणकलशस्मे वारिव्यानजमे बोधवृक्षमाधवने स्माग्नेः धनजमे विरधानजमे गृहास्मे सदस्मे प्रोडाचास्मे वसदास्मे पभृतस्मे त्वगाकारस्मे स्वाहा अग्निस्मे हन्मस्मे अर्कस्मे सूर्यस्मे प्राणस्मे स्वमे धस्मे पृथिवीजमे दिस्मे दिस्मे ज्योतिस्मे चक्विरेणङ्गलयो दिशस्मे यज्ञेनकल्पन्तां च मे रामचमे स्तोमस्मे जुस्मे दीक्षाचमे तपस्मृतस्मे व्रतञ्चमे होरात्रयोर्वृष्ट्या बृहद्रथन्द्रेजमे यज्ञेनकल्पयतां स्वाहा गर्भास्तमे वत्सास्तमे त्रियवस्तमे त्रियभीचमे दित्यवाच्यमे दित्योहीचमे पञ्चावस्तमे पञ्चावीचमे त्रिवत्सस्मे त्रिवत्साचमे दुर्जवाच्यमे दुर्योहीचमे पुष्टवाच्यमे पुष्टोहीचमे पुक्षाचमे वजाचमर्धवस्तमे वेहस्तमे हरण्वाञ्जमे धेनुस्वाहाय यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां भानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुर यज्ञेन कल्पतां कृष्णोत्रो यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्वाहा एकादशमे दशमे पञ्चदशमे सप्तदशमे नवदशमे एकादशमे त्रयोदशमे पञ्चदशमे सप्तदशमे नवदशमे एकविंशतिदशमे त्रयोविंशतिदशमे पञ्चविंशतिदशमे सप्तविंशतिदशमे नवविंशतिदशमे एकत्रिंशतिदशमे त्रयस्त्रिंशतिदशमे चतुस्रदशमे अष्टोदशमे द्वादशमे षोडशमे विंशतिदशमे चतुर्विंशतिदशमे अष्टाविंशतिदशमे द्वात्रिकं झच्चमे हर्त्रिकं झच्चमे चत्वारकं झच्चमे चतुश्चत्वारकं झच्चमे अष्टाचत्वारकं झच्चमे बाजश्च प्रथमश्च अपिजश्च क्रतुश्च जपश्च मूर्धार्यश्चान्द्यायनश्चान्द्यश्च भौवनश्च भवनश्चाधिपदश्च स्वाहा हिडादेवहोरमरुदिजग्ने बृहस्पतिरुक्थामदानजगंशत्विश्वे देवास्तु उक्तवार पृथिवीमातर्मामाहिकं ते मधुमनुष्ये मधुजनुष्ये मधुभक्ष्यामि मधुमदुष्यामि मधुमदह्यन्देवेभ्यो वारमत्यारकं शुश्रूषेण्यां मनुष्येभ्यस्तम्मादेवा अवन्तशोभायै पितॄणमदन्तु स्वाहा ओं शान्तिः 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 जातवेदसे सर्वाभसो मम राधेहतो नदः वेदः सनः परिषदति दुर्गार्विश्वानाभे बृहन्धन् रदात्यग्निस्वाहा
तामग्निवर्णां तपसाज्वलन्तीं वैरोचनीं कर्मफलैर्जुष्टां दुर्गां देवीकं शरणमहं प्रपद्ये सुदर्शदर्शे नमः स्वाहा अग्नेत्मं पारयानं य अस्मान् भस्मभिरतदुर्गार विश्वा भूश्च पृथ्वे बहुलान पर्वे भवातोकायतनजायहिञ्जो स्वाहा विश्वाननो दुर्गः जातवेदस्तन्धन्नापादृतादिपरिषे अग्नेत्रिमन्मनसा गृहाणोः अस्माकं बोध्यविदातनूनां स्वाहा भृतनाजतकं सह मानमग्रमग्निकं प्रेमप्रमात् सहस्रात् शनः परिषदति दुर्गार विश्वाक्षामत्येवादिधरतात्रिक्ति स्वाहा भृत्नोषकमेड्योद्धरेषु धनाद्योदानं यश्च हत्सि स्वाञ्जाग्नेधर्मं प्रयस्वास्मभ्यञ्जतोभगमाय स्वाहा गोभिर्जुष्टमेरोनशक्तन्दवेन्द्रविष्णोरसञ्चरेमः नाकस्य वर्षमभि संवतानो वैष्णवेन् लोकयमादयन्तां स्वाहा कात्यायनाय विद्महे कन्याकुमारधीमहि तन्नो दुर्गः प्रचोदयात् स्वाहा धन्वानागा धन्वानाजिञ्जायेम धन्वानादेवराः समतो रेम शत्रोर्वगामं क्रोणोति धन्वानादुर्वाः प्रदुषो रेम स्वाहा ॐ धन्वानागा धन्वानाजिञ्जायेम धन्वानादेवराः समतो रेम धनुशत्रोरपगामं क्रोणोति धन्वानादुर्वाः प्रदुषो रेम स्वाहा ॐ धन्वानागा धन्वानाजिञ्जायेम धन्वानादेवराः समतो रेम धनुशत्रोरपगामं क्रोणोति धन्वानादुर्वाः प्रदुषो रेम स्वाहा ॐ धन्वानागा धन्वानाजिञ्जायेम धन्वानादेवराः समतो रेम धनुशत्रोरपगामं क्रोणोति धन्वानादुर्वाः प्रदुषो रेम स्वाहा ॐ धन्वानागा धन्वानाजिञ्जायेम धन्वानादेवराः समतो रेम धनुशत्रोरपगामं क्रोणोति धन्वानादुर्वाः प्रदुषो रेम स्वाहा ॐ धन्वानागा धन्वानाजिञ्जायेम धन्वानादेवराः समतो रेम धनुशत्रोरपगामं क्रोणोति धन्वानादुर्वाः प्रदुषो रेम स्वाहा ॐ धन्वानागा धन्वानाजिञ्जायेम धन्वानादेवराः समतो रेम धनुशत्रोरपगामं क्रोणोति धन्वानादुर्वाः प्रदुषो रेम स्वाहा धन्वन्त्रयाय नमः ॐ अस्य श्री सप्तभिः परामात्ताण्डमा आस्यत् सप्तभिः पुत्रैरदितिरुपप्रैत् पूर्यं युगं प्रजाये मृत्यवे त्वत्पुनर्मार्ताण्डमा भारत अस्य श्रीप्रथमचरित्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीमहाकाली देवता नन्दजा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे धर्मार्थे प्रथमचरित्रहवने विनियोगः ब्रह्मर्षये नमः शिरसि गायत्री छन्दसे नमः मुखे श्रीमहाकाली देवतायै नमः हृदये नन्दजाशक्त्यै नमः दक्षिणस्तने रक्तदन्तिकाबीजायै नमः वामस्तने अग्नितत्त्वाय नमः नाभौ न्यसेत् ध्यानं खड्गं चक्रगदेषु चापपरिघान् शूलम्भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेयोवाच स्वाहा सावन्निःसूर्यतनयो यो मनुः कच्यतेष्टमः निशामयतदुत्पत्तिं विस्तराद्गरतों स्वाहा महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोर्वे स्वाहा स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरधो नाम राजाभूत् समस्ते क्षितिमण्डले स्वाहा तस्य पालयतः सम्यक् प्रजाः पुत्राणि पौरसान् बुभूव शत्रुवो भूपाः कोलाविध्वंसिनस्तदा स्वाहा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः स्वाहा ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलार्भिः स्वाहा अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे स्थितः स्वाहा ततो मृगया व्याजेन हृतस्वाम्यस्य भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स्वाहा स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः
प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं स्वाहा तस्थौ किञ्चित् सकालं च मुनिना तेन सत्कृतः इतिश्चेतश्च पितरं तस्मिन् मुनिपराश्रमे स्वाहा सोचिन्तयत्तदा तत्र ममत्वाकृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्भृत्यैः धर्मतः पाल्यतेन वा स्वाहा अजाने सप्रधानो मे शूरहस्ते सदा मतः मम वैरिवशं जातः कान् भोगानुपलप्स्यते स्वाहा ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्तेद्या कुर्वन्त्यन्यमहे भृतां स्वाहा असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितस्वोति दुःखेन क्षयं कोशो गमिष्यति स्वाहा एतच्चान्य च सततं चिन्तयामास पार्थिवः यत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शस स्वाहा सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोकैव कस्मात् त्वं दुर्मना इव लक्ष्यसे स्वाहा इत्यागन्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यः प्रश्रयावनतो नृपं स्वाहा वैश्य उवाच स्वाहा समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तश्च धनधो बाधुसाधुभिः स्वाहा विहीनस्वजनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखीनिरस्तश्चाप्तबन्धुभिः स्वाहा सोऽहन्न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितस्वाहा किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतं स्वाहा कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सदा स्वाहा राजोपवाच स्वाहा येर्निरस्तो भवान् लब्धैः पुत्रदाराधिविर्धनैः स्वाहा तेषु किं भवतस्नेहमनुबध्नातिमानसं स्वाहा वैश्य उवाच स्वाहा एकमे एवमेतद्यथा प्राह भवानस्पद्गतं वचः किं करोमि न बध्नामि मम निष्ठुरतां मनः स्वाहा ये सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः स्वाहा किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु स्वाहा तेषां कृते मे निःश्वासो दौर्मनस्यञ्च जायते स्वाहा करोमि कियन्न मनस्तेष्वप्रीतिषुनिष्ठुरं स्वाहा मार्कण्डेय उवाच स्वाहा ततस्तौ सहितौ विप्रासं तं मुनिं समुपस्थितौ स्वाहा समाधिर्नाम वैश्योऽसौ च पार्थिवसत्तमः कृत्वा ततो यथा न्यायं विधारहन्तेन संविदं स्वाहा उपविष्टौ कदाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ स्वाहा स्वाहा राजोवाच स्वाहा भगवन्तामहं प्रच्छुमिष्टां येकं विदस्वदत् स्वाहा दुःखायन्मे मनसः स्वचित्ता यत्ततां विना स्वाहा मम त्वङ्गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्यस्य किमे तन्मुनिसत्तमस्वाहा अयं जनकृतः पुत्रैर्दारैर्भृत्यैस्तथोऽङ्कितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति स्वाहा एवमेष तदाहञ्च दाद्वावप्यत्यन्तदुःखितो दृष्टिदोषोऽपि विषये ममत्वाकृष्टमानसौ स्वाहा तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता स्वाहा ऋषिरुवाच स्वाहा ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभागयान्ति चैवं पृथक् पृथक् स्वाहा दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तु धारात्रौ प्राणिनस्तल्यदृष्टय स्वाहा ज्ञानिनो मनुजाः सत्यं किन्नु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादय स्वाहा ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्ततोभयो स्वाहा ज्ञाने विसिति पश्यैतान् पतङ्गान् चापचञ्जुषु कनमोक्षाधृतान् मोहात् पीड्यमानानपि क्षुधा स्वाहा मानुषा मनुजा व्याघ्रसाभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि स्वाहा तथापि ममतावर्ते मोहकर्ते निपातिताः महामायाप्रभावेन संसारस्थितिकारिणा स्वाहा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चेषा सया सम्मोह्यते जगत्स्वाहा ज्ञानिनामपि तेजांसी देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति स्वाहा तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये स्वाहा सा विद्या परमा मुक्तेर्हेतुभूता सनातिनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी स्वाहा राजोवाच स्वाहा भगवन् का हि सा देवी महामायेति यां भवान्
ब्रवीति कथमुत्पन्ना सा कर्मास्याष्टकिन्द्विज स्वाहा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा स्वाहा तत्सर्वं शोधमिच्छामि त्वत्तो ब्रह्मविदाम्बर स्वाहा ऋषिरुवाच स्वाहा नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं स्वाहा तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम स्वाहा देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तथा लोके सा नित्याप्यभिधीयते स्वाहा योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्यशेषमुभजत्कल्पान्ते भगवान् प्रभुस्वाहा तदाद्भावसरो घोरो विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तं ब्रह्माणमुद्यतो स्वाहा सनाभिकमले विष्णोस्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तापसरो चोग्रो प्रसुप्तं च जनार्दनं स्वाहा दृष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः विबोधनार्धाय हरेर्हरिनेत्रकृतालयां स्वाहा विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं कृष्णोरुदलां तेजसः प्रभस्वाहा ब्रह्मोवाच स्वाहा त्वं स्वाहा त्वं सुधा त्वं हि विषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता स्वाहा अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा स्वाहा त्वयि तद्धारिते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमुत्स्यन्ते च सर्वदा स्वाहा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये स्वाहा महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महेश्वरी स्वाहा प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा स्वाहा त्वं श्रीस्त्वमीश्वरीस्त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तु धातुष्टिः त्वं शान्तिः क्षान्तिरेव च स्वाहा खड्गिनी परमेश्वर खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिणी चापिनी बाणभुषुण्डी परिघायुधा स्वाहा सौम्या सौम्यतरा शेषा सौम्येभ्यस्तुतिसुन्दरी परापराणां परमात्ममेव परमेश्वरी स्वाहा यच्च किञ्चित् क्वचित् त्वस्तो सतसद्वाखिलात्मके तस्य सर्वस्य या शक्तिः साप्तं किं स्तूयसे मया स्वाहा या त्वया जगत्सृष्टा जगत्पात्यत्तयो जगत् सोऽपि निद्रापशुन्नीतः कस्त्वां स्तोतुमहेश्वर स्वाहा विष्णुः शरीरग्रहणमहमीशानयेव च कारितास्ते तोतस्त्वां कस्तोतं शक्तिमान् भवेत् स्वाहा सा त्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयेतो दुराधर्षौ असुरो मधुकैटभौ स्वाहा प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु स्वाहा बोधश्चक्रे तामस्य हन्तुमेतो महासुरौ स्वाहा ऋषिरुवाच स्वाहा एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ स्वाहा नेत्रास्य नासिका बाहो हृदयेभ्यस्तु धोरसः यद्गम्यदर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः स्वाहा उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेः शयनात् ततः स ददृशे च तौ स्वाहा मधुकैटभौ दुरात्मानौ अतिवीर्यपराक्रमो क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमो स्वाहा समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुस्वाहा तावत्प्रतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियतामिति केशवं स्वाहा श्रीभगवानुवाच स्वाहा भवेता मध्यमे तुष्टौ मम वध्यावभावपि स्वाहा किमन्येन वरेणात्र एतावद्धिवृतं मया स्वाहा ऋषिरुवाच स्वाहा वञ्चिताभ्यामिति तथा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षण स्वाहा आवाञ्जहिनयित्रोर्वीसलिलेन परिप्लुता स्वाहा ऋषिरुवाच स्वाहा तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसीतयो स्वाहा एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणुवदामि ते ऐं वों स्वाहा श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये प्रथमः ओं नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै चण्डीपरदेवतायै कामेश्वरी महादेव्यै महा आहुतिं समर्पयामि नमः स्वाहा जगदम्बा कामेश्वर्यम्बार्पणमस्तु ఉంటారా వాళ్ళకి సంపూర్ణంగా ఉంటుంది ఉంటా
ओम अस्य श्रीमध्यमचरित्रस्य विष्णुऋषिः वृष्णिच्छन्दः श्रीमहालक्ष्मीर्देवता शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्धे अर्धार्धे हवने मध्यमचरित्रहवने विनियोगः विष्णुऋषये नमः शिरसि वृष्णिच्छन्दसे नमः मुखे श्रीमहालक्ष्मीदेवतायै नमः हृदये शाकम्भरी शक्तये नमः दक्षिणस्तने दुर्गाबीजायै नमः वामस्तने वायुतत्त्वाय नमः नाभौ न्यसेत् ध्यानम् अक्षस्रक् परशो गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तमसिञ्च जन्मजलजं घण्टां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रबालप्रभां सेवे सैरिभमर्धनीमिह महालक्ष्मीं सरोजस्थिताम् ॐ नमश्चण्डिकायै ॐ ह्रीं ऋषिरुवाच स्वाहा देवासुरमुपोद्युब्ध पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे स्वाहा तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरस्वाहा ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ स्वाहा यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरं स्वाहा सूर्येन्द्राज्ञनलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वाहा स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा महिषेण दुरात्मना स्वाहा एतद्वः कथितं सर्वममरारिपिचेष्टितं शरणं च प्रसन्नास्म्यो वधस्तस्य विचिन्त्यतां स्वाहा इत्थन्निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकटिलान्नौ स्वाहा ततोतिकोपपूर्णस्य चक्रणोपदनात् ततः निश्चक्राममहत्तेजो ब्रह्मणा शङ्खरस्य च स्वाहा अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत स्वाहा अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं तुदृशस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरं स्वाहा अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तदभून्नारी व्याप्तलोकत्रयं दृशा स्वाहा यदभूच्चां भवन्तेजस्तेना जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा स्वाहा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुव स्वाहा ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका स्वाहा तस्याः सुदन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा स्वाहा भ्रुवौ च सन्ध्ययोस्तेजश्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा स्वाहा ततः समस्तदेवानां तेजो राशिसमुद्भवा तां विलोक्यमुदं प्रापुरमरा महिषार्दिता स्वाहा शूलं शूलात्मनिष्कृष्य ततौ तस्यैपि नाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः स्वाहा शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधे स्वाहा वज्रमिन्द्रस्समुत्पाट्य कुलिशातमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् स्वाहा कालदण्डाद्यमोदण्डं पाशं चाम्पुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलं स्वाहा समस्तरोपकूपेषु निजरस्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्यै जन्मजनिर्मलं स्वाहा क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च स्वाहा अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमं स्वाहा अङ्गुलीयकरत्नानि समस्तान्याहृता अंगसमस्ता स्वंगलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिर्मलं स्वाहा हस्तान्यनेकरूपाणि तथा भेद्यं च दंशनु अम्लानपङ्कजां मालां शिरस्सिरसि चापरां स्वाहा अतदज्जलधिस्तस्यै पङ्कजं चातिशोभनु हिमवान् वाहनं सिंहं रत्नानि विविधानि च स्वाहा तदापशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं स्वाहा नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा स्वाहा सम्मानिदाननादोच्चैः साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णवा पूरितन्नभस्वाहा अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुभुः सकलालोकाः समुद्राश्च कंपिरे स्वाहा
चचालवसुधा चेरुस्सकलाष्टमीधराः जयेति च मुदा देवास्तामोचु सिंहवाहिनीं स्वाहा तुष्टुपुर्मनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारय स्वाहा सन्नद्धाखिलसैन्यास्ते समुक्तस्तुरतायुधाः आह्किमेतति क्रोधादाभाष्यमहिषासुरस्वाहा अभ्यधावत तं शब्दमशेषैरसुरैर्वृतैः सतदर्शततो देवीं व्याप्तलोकत्रयं त्वषा स्वाहा 2 నిమిషాలు त्रयंतुषा स्वाहा पादाक्रांत्यान्तभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपाताळां धनुज्यानिस्वनेन तां स्वाहा विशोभजसहस्रेण समत्तात् व्याप्य संस्थिताम् अतः प्रववृते युद्धं तया देव्यासुरद्विषां स्वाहा शस्त्रास्त्रैर्बहुधा मुक्तिरादीपितदिगन्तरं महिषासुरसेनानीश्चक्षुराख्यो महासुरस्वाहा युधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामैतैः षड्भिरुदग्राख्यो महासुरस्वाहा अयुध्यतायुतानां च सहस्रेण महाहनुः 50 नीतैरसिलो महासुरस्वाहा अयुतानां शतैः षड्भिर्बाष्कलो युधेरणे गजवाचिसहस्रौघैरणेकैः परिवारितस्वाहा ऋतोर्धानां कोट्या च युद्धे तस्मिन् युध्यता बिडालाख्यो युतानां च 50 स्वाहा युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनाकैर्वृता स्वाहा युधुस्संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तो रथानां दन्तिनां तथा स्वाहा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा स्वाहा युधुस्संयुगे देव्या खड्गैः परशुपट्टिसैः केचिच्च चक्षुषशक्तिः केचित् पाशां तथा परे स्वाहा देवीं खड्गप्रहारैस्तो तेतां हन्तं प्रचक्रमुः सापि देवी तस्तानि शस्त्राण्यस्त्राणि चण्डिका स्वाहा लीलयैव प्रचिच्छेदा न च शस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः स्वाहा उमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोऽधुतसटो देव्यावाहनकेसरी स्वाहा यचारासुरसैन्येषु वनेष्वबहुतासनः विश्वासान्ममुजेयांश्च युध्यमानारणेऽम्बिका स्वाहा च एव सद्यः सम्भूता गणाशतसहस्रशः युधिस्ते प्रशुभिर्बिन्दिपालासिपट्टिसैः स्वाहा नाशयन्तोऽसुरगणान् देवा देवी शक्त्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्खान् तथा परे स्वाहा मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः स्वाहा खड्गादिभिश्च शतशो रजघानमहासुरान् पातयामास जैवान्यान् घण्टास्वनविमोहितान् स्वाहा असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयित् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे स्वाहा विपोधितानि पातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन भुषं हता स्वाहा केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तरासरौघेन कृताः केचिद्रणाजरे स्वाहा सेनानुकारिणः प्राणान् ममुचस्तुरशार्दनाः केषाञ्चिद्बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे स्वाहा शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घाः स्वपरे पेतुर्व्यां महासुराः स्वाहा एकबाह्वक्षचरणाः केचिद्देव्याधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः स्वाहा कबन्धायुधुर्देव्या गृहीतपरमायुधाः पुनर्दुष्टापरे तत्र युद्धे तुर्यलयाश्रिताः स्वाहा कबन्धाश्चिन्नशिरसः खड्गशक्तिरुष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुरः स्वाहा पातितैर्धिनागाश्वैरसरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारण स्वाहा शोणितौघा महानद्यः सत्यस्तत्र प्रसुत्सृपुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां स्वाहा क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्यक्षयं युधावन्यस्तृणदारुमहाचयं स्वाहा स च सिंहो महानादमुत्सृजन् धृतकेशरः शरीरेभ्योमसारेमसूमरारीणामसो निपविचिन्वति स्वाहा देव्या गणेशस्तत्र कृतं युद्धं तथासुरैः यथैषां तुष्टुपुर्देवाः पुष्पवृष्टिमुचो दिवि ऐं ॐ स्वाहा साङ्गायै परिवारायै स्वाहनायै स्वाहितायै श्रीक्षजायै प्रदेवायै कामेश्वरी महादेवी समर्पयामि नमः स्वाहा कामेश्वरात्मनमस्तु जय दुर्गे जय दुर्गे जय दुर्गे हर दुर्गे हर दुर्गे हर दुर्गे सत्या संवेदमानस्य कामाः श्रीजगदम्बा कामेश्वरीर्वात्मनमस्तु
ఓం నమశ్చండికాయై ఓం ఋషిరువాచ స్వాహా నిహన్యమానం దత్సైన్యమవలోక్య మహాసురः సేనానేశ్చక్షురః కోపాద్యయోద్ధుమధాంబికాం స్వాహా తతో దేవీం సదేవీం శరవర్షేణ పవర్ష సమరే సురः యథా మేరుగిరే శృంగంతోయవర్షేణ తోయద స్వాహా తస్య చిత్వా తతో దేవీ లీలయైవ శరోత్కరాన్ జఘానతురగాన్ బాణైర్యంతారం చైవ వాజినాం స్వాహా చిచ్ఛేద చ ధనుస్సద్యోధ్వజం చాతి సముచ్ఛ్రితం వివ్యాధ చైవ గాత్రేషు చిన్నధన్వేన మాషుగై స్వాహా విచ్ఛిన్న ధన్వా విరధో హతాశ్వో హతసారథి అభ్యదావతాన్ దేవీం ఖడ్గచర్మధరోసుర స్వాహా సింహమాహత్య ఖడ్గేన తీక్ష్ణధారేణ మూర్ధని ఆజఘానభుజే సవ్యే దేవీమప్యతివేగవాన్ స్వాహా హరే తస్మిన్ మహావీర్యే మహిషస్య చమూపతౌ ఆజగామగజారూఢశ్చామదస్త్రిషదార్దన స్వాహా సోపి శక్తిం మోచాధా దేవ్యాస్తామంబికాం ధృతాం హంకారాభిహతాం భూమౌ పాదయామాస నిష్ప్రభాం స్వాహా భగ్నాం శక్తిర్నిపతితాన్ దృష్ట్వా క్రోధసమన్వితః చిక్షేపచామరశూలం బాణైస్తరపి చాచ్చినత్ స్వాహా ततः सिंहः समुत्पत्त्या गजगुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रषारिणः स्वाहा युध्यमानो ततस्तौतो तस्मान्नागान् महीङ्गतो युधातेति सम्रब्धौ प्रहारैरतिदारुणैः स्वाहा ततो वेगात् समुत्पत्त्या निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतं स्वाहा उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करार्श्च निपातितः स्वाहा देवी क्रुद्धा कदापातैश्चूर्णयामास चोद्धतं बाष्कलं बिन्दिपालेन बाणैस्ताम्रन्तधान्दकं स्वाहा उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी स्वाहा बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयं स्वाहा एवं संक्षीयमाणैति स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् स्वाहा कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् स्वाहा वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले स्वाहा निपात्य प्रमधानीकम् अभ्यधापतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिकां स्वाहा सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चान् चिक्षेपचरणाद च स्वाहा वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेन तस्याब्धिः प्लावयामास सर्वतः स्वाहा दुतशृङ्गविभिन्नाश्च खण्डं खण्डं युयुर्घनाः श्वासानिलास्ताश्शतशो निपेतुर्नभसोचला स्वाहा इति क्रोधसमात्मातामापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् स्वाहा साक्षिप्त्वा तस्य वैपाशं तम्पबन्धमहासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे स्वाहा ततः सिंहो भत्सद्यो यावत् तस्याम्बिका शिरः चिनत्तितावत्पुरुषः खड्गपाणिर्दृश्यत स्वाहा तत एवाशु पुरुषं देवी जिच्छेदसायकैः थं खड्गचन्मना सार्धं ततः सोऽभून्महागजस्वाहा करेण च महासिंहं तञ्च गर्षजगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत स्वाहा ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं स्वाहा ततः क्रुद्धो जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना स्वाहा ननर्दचासुरस्सोऽपि बलवीर्यमतोद्धतः विषाणाभ्यां च जक्षेप चण्डिकां प्रतिबोधरान् स्वाहा सा च तान् बहतां तेन चूर्णयन्ती शरोत्करैः वाच तं मदोद्भूतमुखरागाकुलाक्षरं स्वाहा देव्युवाच स्वाहा गर्ज गर्ज अत्तीस्को हिंदेवस्य
ఇచ్చేసావా? ఓం గర్జ గర్జక్షణం మూఢ మధుయావర్తివాం యహం మయా త్వయహతే త్రైవ గర్జిష్యంత్యాశు దేవతా స్వాహా. ఋషిరువాచ స్వాహా ఏవముక్త్వా సముత్పత్త్యా సారూఢాతం మహాసురం పాదేనాక్రమ్య కంఠే చ శూలేనైవ మతాడయత్ స్వాహా. తతः సోऽపి పదాక్రాन्तస్తయా నిజముఖాत् తతः అర్ధనిష్క్రాంత ఏవాసీద్ దేవ్యా వీర్యేణ సంవృతः స్వాహా. అర్ధనిష్క్రాంత ఏవాసౌ యుధ్యమానో మహాసురः తయా మహాసినా దేవ్యా శిరశ్చిత్వా నిపాతితः స్వాహా. ततो हाहाकृतं सर्वं दैत्यसैन्यन्ननाशतत् प्रहर्षं च परञ्जग्मुः सकला देवतागणाः स्वाहा. पुष्टपुस्तां सरा देवीं सह दिव्यैर्महर्षिभिः जुगुर्गन्धर्वपतयो नृतश्चाप्सरो गणाः स्वाहा. श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीयः. ॐ नमो देव्यै महादेव्यै शिवायै सत्तन्नमः. नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै कामेश्वरी महादेवी महाहुतं समर्पयामि नमः स्वाहा. कामेश्वर्यार्पणमस्तु. जय दुर्गे जय दुर्गे जय दुर्गे हर दुर्गे हर दुर्गे हर दुर्गे सत्या सन्देहजमानस्य कामाः. श्रीजगदम्बा कामेश्वरी अम्बार्पणमस्तु. అందివనా తీసివనా ఏం కావాలి? ఓం నమశ్చండికాయై ఓం ఋషిరువాచ స్వాహా. శక్రాదయः సురగణా నిహతే దివీర్యే తస్మిన్ దురాత్మని సురారిబలే చ దేవ్యా तां तुष्टपुः प्रणतिनम्रशिरोधिरां शावाग्भिप्रहर्षपुलकोद्गमचारुदेहा स्वाहा. देव्यायया तदमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्मविदधाति शुभानुसान् स्वाहा. यस्याः प्रभावमुतलं भगवान्नन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु स्वाहा. या श्री स्वयं सुकृतिनां भुवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जातान् त्वान्नतास्म परिपालय देवि विश्वं स्वाहा. किं वर्णयाम तवरूपमचिन्त्य मे यत्किञ्चातिवीर्यमुसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु स्वाहा. हेतुः समस्तजगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिरप्यपारा. सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या स्वाहा. यस्यास्तमस्तसुरदासमुदीरणेनातृप्तिं प्रयान्ति सकलेषु मुखेषु देवी स्वाहा. शिवै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमात एव जनैः स्वधा च स्वाहा. या मुक्तिहेतुरपि चिन्त्य महाव्रता त्वमभ्यस्यसे सुनीयतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी स्वाहा. शब्दात्मिका सुविमलर्यजुषान्निधानमुद्गीधरं यमदपाठपताञ्च साम्नां देवी त्रयी भगवती भवभावनाया वार्तासि सर्वजगतां परमार्तिहन्त्री स्वाहा. मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा स्वाहा. ईषत्सः सुममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि भक्त्यै वक्त्रं विलोक्यतहसा महिषासुरेण स्वाहा. शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके खड्गं पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च स्वाहा. दृष्ट्वा तु देवी कुपिलं प्रकुटीकराळमुद्यच्च शाङ्कसदृशच्च वियन्न सद्यः प्राणान् मुमोच महिषस्ततदैव चित्रं कैर्जीव्यते ते हि कुल्पितान्तकदर्शनेन स्वाहा. देवी प्रसीद परमा भवती भवाया सद्यो विनाशयति कोपवती कुलानि विज्ञातमेतदधुनैव यतस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य स्वाहा. ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः
धन्यास्त एव निभृतात्मजपुत्रधारा येषां सदाभ्युदयता भवति प्रसन्ना स्वाहा धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भगवती प्रसादाल्लोकत्रयेऽपि फलदाननुदे तेन स्वाहा दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता स्वाहा येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तो मत्पेति नूनमिनिहितान् विनिहंसि देहि स्वाहा दृष्ट्वैव किन्न भवति प्रकरोति भस्मा सर्वासुरानिषयत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तरिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपितेषु साध्भिः स्वाहा खड्गप्रभानीकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तः विनिहेन दृशोऽसुराणां यन्नागदा विलयमंशमदिन्दखण्ड योग्यानन्तमविलोकयतां तदेतत्स्वाहा योग्यानन्तमविलोकयतां तदेतत्स्वाहा दुर्वृत्तवृत्तशमनं तपदेविशीलं दूरं तथैव तविचिन्त्य मुकुल्यमन्यैः वीर्यञ्च हन्तु हृतदेव दुर्वृत्तवृत्तशमनं तपदेविशीलं रूपं तथैव तविचिन्त्य मतुल्यमन्यैः वीर्यञ्च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव तया त्वयेत्थं स्वाहा तेनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा परमनिष्ठुरता च दृष्ट्वा त्वय्येव देवि वरते भुवनत्रयेऽपि स्वाहा त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातुं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमन्मुन्मदसुरारिभवन्नमस्ते स्वाहा शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापद्यानिस्वनेन च स्वाहा प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तधेश्वरी स्वाहा सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मां सदा भुवं स्वाहा खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः स्वाहा ऋषिरुवाच स्वाहा एवं सुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः स्वाहा भक्त्या समस्तैः सदृशैर्दिव्यैर्धूपैः सुधूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् स्वाहा देव्युवाच स्वाहा प्रियतां तृषाः सर्वे तस्मत्तोऽभिवाञ्छितं स्वाहा देवावूच स्वाहा भगवत्या कृतं सर्वं न किञ्चिदपशिष्यते यदयं निहतशत्रुरस्माकं महिषासुरस्वाहा यदि चापि परोदेयस्त्वयास्माकं महेश्वरी संस्मृतात्पन्नो हिंसेधाः परमापदस्वाहा यश्चमर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने स्वाहा तस्य वित्तर्धिविभवैर्धनधारादिसम्पदां वृद्धये स्मत्प्रसन्नात्मं भवेदा सर्वदाम्बिके स्वाहा ऋषिरुवाच स्वाहा इति प्रसादिता देवैर्जगदोत्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बुभुवान्तर्हिता नृपस्वाहा इत्येतत्कथितं भूप सम्भूता सा यदा पुरा देवी देवशरीरेभ्यो जगत्त्रयितैषिणी स्वाहा पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वराय दुष्टदैत्यानां तथा शुम्भनुशुम्भयो स्वाहा रक्षणाय च लोकानां देवानाम् उपकारिणी तच्छृणुष्व मयाख्यातं यथावत् कथयामि ते ह्रीं वों स्वाहा मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चतुर्थः कुट्टेवा ओं नमो देव्यै महादेव्यै शिवायै सद्दन्नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै सशक्तिकायै चण्डी परदेवतायै कामेश्वरी महादेव्यै महा आहुतिं समर्पयामि नमः स्वाहा अस्य श्री उत्तमचरित्रस्य रुद्रऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे कामार्थे हवने विनियोगः रुद्रऋषये नमः शिरसि अनुष्टुप्छन्दसे महामुखे
महासरस्वती देवतायै नमः हृदये भीमाशक्तये नमः दक्षिणस्तने भ्रामरी बीजाय नमः वामस्तने सूर्यतत्त्वाय नमः नाभौ न्यसेत् ध्यानं घण्टाशोलहलानि शङ्खमसले चक्रं धनुस्सायकान् हस्ताब्जै दधतीङ्घनान्तविलसच्छीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां तु जगतामाधारभूतां महा पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनीं ॐ नमश्चण्डिकायै ॐ क्लीं ऋषिरुवाच स्वाहा पुराशुम्भनुशुम्भाभ्यां सुराभ्यां सजीवतेः त्रैलोक्यं यज्ञभागाश्च हृतापदबलाश्रयात् स्वाहा तावेव सूर्यतां तद्वदधिकारं तथैन्दवं कौबेरमधयाम्यञ्च चक्राते वरुणस्य च स्वाहा तावेव वसवर्धिञ्च चक्रतुर्वह्निकर्म च ततो देवावनिर्धूता भ्रष्टराज्याः पराजिताः स्वाहा हृदाधिकारास्दृशाः साभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां स्वाहा तयास्माकं रोदत्तो यथा वत्सु स्मृताखिलाः भवतान्नाशयिष्यामि तत्क्षणात् परमापदस्वाहा इति कृत्वा मतिं देवा हिमवन्दन्नगेश्वरं जग्मस्तत्र कृतो ततो देवीं विष्णुमायां प्रतुष्टुपस्वाहा देवावोचु स्वाहा नमो देव्यै महादेव्यै शिवायै सतन्नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मृतां स्वाहा रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्यै सुधायै सतन्नमः स्वाहा कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कौर्म्यै नमो नमः नैऋत्यै भूवृतां लक्ष्मी सर्वाण्यै ते नमो नमः स्वाहा दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सतन्नमः स्वाहा अतिसौम्यातिरौद्रायै ऋतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः स्वाहा या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु लज्जारूपेण संस्थिता लक्ष्मीरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु
विभ्रान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा इन्द्रियाणामधिष्ठात्री भूतानां चाकलेषु या भूतेषु सततं तस्यै व्याप्यै देव्यै नमो नमः स्वाहा चितिरूपेण याकृत्समेतद्व्याप्य स्थिता जगत् नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा सुधासुरैः पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतसान् शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापद स्वाहा या साम्प्रतञ्चोद्धततैत्यतापि तैरस्माभिरीषा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः स्वाहा ऋषिर्वाच स्वाहा एवं स्तवादयुक्तानां देवानां तत्र पार्वती स्नातमभ्यायतो ये जाह्नव्या नृपनन्दन स्वाहा सा ब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिस्तो यतेऽत्र का शरीरकोशदश्चास्या समुद्भूता ब्रवीच्छिवा स्वाहा स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरेण शुम्भेन पराजितैः स्वाहा शरीरकोशात् यत्तस्याः पार्वत्या निःसृताम्बिका काशिकेति समस्तेषु ततो लोकेषु गीयते स्वाहा तस्कां विनिर्गतायान्तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया स्वाहा ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्शचण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयो स्वाहा ताभ्यां शुभाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलं स्वाहा नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्वाहा श्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा पातु तिष्ठति दैत्ये सातु तिष्ठति दैत्येन्द्रस्तां भवान् द्रष्टुमर्हति स्वाहा यानि रत्नानि मनयोगजाश्वादीनि वै प्रभो त्रैलोक्येति समस्तानि साम्प्रतं भान्ति ते गृहे स्वाहा ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुष्टायं तथैवोच्चैः स्वाहय स्वाहा विमानं हंससंयुक्तं येतत् तिष्ठति ते अङ्गणे रत्नभूतमिहानीतं यदासीत् वेधसोद्भुतं स्वाहा निधिरेष महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौचाब्दिर्मालाम्लानपङ्कजां स्वाहा छत्रं ते वारुणङ्गेः काञ्चनस्रावितिष्ठति धायं स्यन्दनवरो यः पुरासीत् प्रजापते स्वाहा मृत्योरुत्क्रान्तिदानामशक्तिरीषत्वया हृता पाशसलिलराज्यस्य भ्रातुस्तव परिग्रहे स्वाहा अनुशुम्भस्याद्विजाताश्च समस्ता रत्नजातयः वह्निश्चापि दौतुभ्यम् अग्निशौचे च वाससे स्वाहा एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते स्वाहा ऋषिरुवाच स्वाहा अनुशम्येति वचशुम्भस्तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरं स्वाहा इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघुस्वाहा स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने कथाञ्च देवीं ततः प्राहस्लक्ष्मं मधुरया गिरा स्वाहा दूतमुवाच स्वाहा देवी दैत्येश्वरशुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागत स्वाहा अव्याहताज्ञः सर्वासु यस्सदा देवयोनिषोर्जिदाखिलदैत्यारिः स यदाह शृणुष्व तत्स्वाहा मम त्रैलोक्यमखिलं मम देवापशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् स्वाहा त्रैलोक्ये वररत्नानि मम वश्यान्यसेटतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनं स्वाहा क्षीरोदमदनोद्भूतमश्वरत्नं ममामरैः उच्चैः श्रवससंज्ञं तत्प्रणिपत्य समर्पितं स्वाहा यानि चान्यानि देवेषु गन्धर्वेषु उरकेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्वाहा श्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सात्वमस्मानुपागच्छ यतो रत्नभुजो वयं स्वाहा माम्बा ममानुजं वापि निशुम्भमृविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूतासि वय्यत स्वाहा परमैश्वर्यमधुरं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज स्वाहा ऋषिरुवाच स्वाहा इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगो दुर्गा भगवती भद्रा येदं धारिते जगत्स्वाहा देव्युवाच स्वाहा सत्यमुक्तं त्वया नात्र मिथ्याकञ्चिद्वयोदितं त्रैलोक्याधिपतिशुम्भो निशुम्भश्चापि तादृशस्वाहा किं तत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया पराकृता स्वाहा यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति स्वाहा तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु स्वाहा दूत उवाच स्वाहा आवलिप्तासि मयिवं त्वं देवी ब्रूहि ममाकृतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयो स्वाहा अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्री त्वमेकिका स्वाहा इन्द्राद्याः सकला देवास्तस्तुर्येषान्न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रियास्यसि सम्मुखे
मुखं स्वाहा सात्वं गच्छमयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणबिद्धोता गौरवामागमिष्यति स्वाहा देव्युवाच स्वाहा एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स्वाहा सत्वं गच्छमयोक्तं ते यदे तत्सर्वमादृतः तथा चक्षुषुरेन्द्राय स च युक्तं करोतु तत्स्वाहा श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये पञ्चमः ॐ नमो देव्यै महादेव्यै शिवायै सतन्नमः चण्डीपरदेवतायै कामेश्वरी महादेव्यै महाआहुतिं समर्पयामि जगदम्बा जय दुर्गे जय दुर्गे जय दुर्गे हर दुर्गे हर दुर्गे हर दुर्गे सत्यासुन्दरमानस्कामा ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच स्वाहा इत्याकन्यवचो देव्याः सदोतो मर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात् स्वाहा तस्य दूतस्य तद्वाक्यमाकन्यासुरराट्टतः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं स्वाहा हे धूम्रलोचनाशुत्वं सुसैन्यपरिवारितः तामानैपलाद्दुष्टां केशाकर्षणविह्वलां स्वाहा तत्परित्राणतः कश्चिद्यदि वोत्तिष्ठते वदः हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा स्वाहा ऋषिरुवाच स्वाहा तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतषष्ट्या सहस्राणामसुराणां धृतं ययौ स्वाहा स दृष्ट्वा तां ततो देवीं महिषाचलसंस्थितां स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैः प्रियाहीति मूलं शुम्भनिशुम्भयो स्वाहा न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयां यस्या केशाकर्षणविह्वलां स्वाहा देव्युवाच स्वाहा दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किन्ते करोम्यहं स्वाहा ऋषिरुवाच स्वाहा इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मा सा चकाराम्बिका ततः स्वाहा अथ गृद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः स्वाहा ततो धुतसटः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहन स्वाहा कांश्चित्करप्रहारेण दैत्या च नान्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघान च महासुरान् स्वाहा केषाञ्चित्पाटयामास नभैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् स्वाहा विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां धृतकेसरस्वाहा क्षणेन तद्बलं सर्वं क्षयन्नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोऽपि ना स्वाहा श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयतं कृत्सं देवी केसरिणा ततः स्वाहा शुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ स्वाहा हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघुस्वाहा केशाश्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि स्तुता शेषायुधैः सर्वैरसुरैर्विहन्यतां स्वाहा तस्यां विनिर्गतां यान्तु कृष्णाभूत्सापि पार्वती अव्याहताज्ञः सततो एवमेतद्बलिशुम्भो निशुम्भश्चातिवीर्यवान् तस्यां हतायां दुष्टायां सिंहेन विनिपातिते शीघ्रमानीयतां बद्ध्वा गृहीत्वा तामधाम्बिकां स्वाहा श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये नमो देव्ये महादेव्ये शिवायै नमः नमः नियतास्पदां सांगायै सुप्रभायै वाहनायै सायुधायै सशक्तिकायै चण्डीपरदेवतायै कामेश्वरी महादेव्यै आहुतिं समर्पयामि जय दुर्गे जय दुर्गे जय दुर्गे हर दुर्गे हर दुर्गे हर दुर्गे सत्यासुन्दरमानस्य कामा
जगदम्बा कामेश्वरीम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। ॐ ऋषिरुवाच स्वाहा आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्यच्युतायुधा स्वाहा उदृशस्ते ततो देवीमीषद्दासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने स्वाहा ते दृष्ट्वा तां समादातु मुद्यमं चक्ररुद्यताः आकृष्टचापासिधरास्तधान्ये तत्समीपका स्वाहा ततः कोपञ्चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्यावदनं मषीवर्णमभूत्तदा स्वाहा भ्रुकुटीकुटिलात्तस्या ललाटफलकाधृतं कालीकराळवदनाभिनिष्क्रान्तासिपाशिनी स्वाहा विचित्रखड्वाङ्गदरा नरमाला विभूषणा भीपिचर्मपरिधाना शुष्कमांसातिभैरवा स्वाहा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादा पूरितदिङ्मुखा स्वाहा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र मरारीणामभक्षयत तद्बलं स्वाहा पार्ष्णिग्राहाङ्कुशग्राही योधघण्टासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् स्वाहा अधैवयोधं तुरगोरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवं स्वाहा एकं जग्राह केशेषु ग्रीवायामधचापरं पादेनाक्रम्य दैवान्यमुरसास्यमुपोधयत् स्वाहा तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन चग्राहर्षा दशनैर्युधितान्यपि स्वाहा बलिनां तद्बलं सर्वमसुराणां निपातितम् अपर्दा भक्षयच्चान्यानन्यांश्च ताडयत्तथा स्वाहा असिनानि हताः केचित् खड्वाङ्गताडिताः जग्मर्विनाशमुसुरादन्ताग्राभिहतस्तथा स्वाहा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोभिद्रवताङ्कालीमतिभीषणां स्वाहा शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्रैः सहस्रशस्वाहा तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यदार्कबिम्बानि सुबहोनि घनोधरं स्वाहा ततो जहासा तरुषा भीमं भैरवनादिनी कालीकराळवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला स्वाहा उत्थाय च महासिंहं देवी चण्डमधावता गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् स्वाहा अधमुण्डोऽभ्यदापत्तान् दृष्ट्वा चण्डन्निपातितं तमप्यपातयद्भूमौ सा खड्गाभिहतं वृषा स्वाहा हतशेषं ततः सैन्यं दृष्ट्वा चण्डन्निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं स्वाहा शिरश्चण्डस्य गाळी च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकां स्वाहा मया तवात्रोपहृतौ चण्डमुण्डौ महापुषु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यति स्वाहा हनिष्यसि स्वाहा ऋषिरुवाच स्वाहा तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकां पच स्वाहा चण्डिका पच स्वाहा यस्मात् चण्डं च मुण्डं च गृहीत्वा त्वमुपागता सा पुण्डेति ततो लोके ख्याता देवी भविष्यति स्वाहा श्रीमार्कण्डेय पुराणे सावर्णिके मन्त्रे देवी माहात्म्ये सप्तमः महादेव्ये शिवायै सततं नमः ममप्रकृत्यै सदायै नेता सदा सदाम् आंगाये सपरिवाराये समाहनाये आयुधाये शिक्षकाये चण्डीपुरदेवताये कामेश्वरी महादेवी महाआहुतिं समर्पयामि नमः स्वाहा वीरजनकाकान्तार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे हर दुर्गे हर दुर्गे हर दुर्गे सत्यास्सुन्दरेजमानस्य कामाः। ओं नमश्चण्डिकायै। ओं ऋषिरुवाच स्वाहा चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयते स्वसुरेश्वर स्वाहा तः कोपपराधीना चेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः स्वाहा अद्य सर्वबलैर्दैत्याः शरशीतिरतायुधाः कंबूनां चतुराशीतिर्निर्यान्तस्वबलैर्यत स्वाहा कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया स्वाहा कालकादौर्हृदामौर्याः कालकेयाः सुधासुराः युद्धाय सज्जा निर्यान्तो आज्ञयात् त्वरिता मम स्वाहा इत्याज्ञप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यः सहस्रैर्बहुभिर्वृतस्वाहा आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं यास्तनैः पूरयामास धरणी गगनान्तरं स्वाहा
ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपब्रह्मयत् स्वाहा धनुर्जा सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारिताननः स्वाहा तन्निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशौ देवी सिंहस्तथा काली सरोषैः परिवारिता स्वाहा एतस्मिन्नन्तरे भूपा विनाशाय सुरद्विषा भवायामरसिंहानामतिवीर्यबलान्विता स्वाहा ब्रह्मेशगः विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्योऽपि निष्क्रम्य तद्रूपैश्चण्डिकां ययुः स्वाहा यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिः असुरान् योद्धुमायौ स्वाहा हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणशक्तिब्रह्माणि साभिधीयते स्वाहा माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखाविभूषणा स्वाहा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्यायो दैत्यादम्बिका गहरूपिणी स्वाहा अधैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपायौ स्वाहा यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रतीतनुं स्वाहा नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहति स्वाहा वज्रहस्ता तथैवेन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा स्वाहा अतः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकां स्वाहा ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्रुग्रा शिवा शतननादिनी स्वाहा सा चाह धूम्रजटिलम् ईशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयो स्वाहा ब्रूहि शुम्भन्निशुम्भं च दानवापतिगर्वितो ये चान्ये दानवास्तत्र युद्धाय समुपस्थिता स्वाहा त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयातपातालं यदि जीवितुमिच्छतः स्वाहा बलाबले पादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत दुर्प्यन्तो मच्छिवाः पिषितेन पस्वाहा यतो नियुक्तो दौत्येन तया देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता स्वाहा तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमर्षा पूरिता जग्मर्यतः कात्यायनी स्थिता स्वाहा अतः प्रथममेवाग्रे शरशक्तिवृष्टिवृष्टिभिः उपवर्षरुद्धितामर्षास्तान् देवी ममरारय स्वाहा सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयाद्धमाता धनुर्मुक्तैर्महेषुभिः स्वाहा तस्या कृतस्तथा काली शूलपातविधारितान् खट्वाङ्गपोधितांश्चारीन् कुर्वन्ति विचरन्तदा स्वाहा कमण्डलुजलाक्षेपा हतवीर्यान् हतोजसः ब्रह्माणि जागरोच्छत्रोण्येन येन स्मधापति स्वाहा माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघानकौमारी तथा शक्त्यातिकोपना स्वाहा ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघप्रवर्षिण स्वाहा तुण्डप्रहारविध्वस्तादंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्यान्यपतञ्चक्रेण च विदारिता स्वाहा नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च चाराजो नादापूर्णदिगन्तरा स्वाहा चण्डाट्टहासैरसुराः शिवदूत्यभिधूषिताः पेतुः पृथिव्यां पतितान् ताञ्चकाराधसा तथा स्वाहा इति मातृगणं क्रुद्धं मर्दयन्तं महोसरान् इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्वेदुर्देवारिसैनिकाः स्वाहा नेषुर्देवारिसैनिकाः स्वाहा पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरस्वाहा रक्तबिन्दुर्यथा भूमौ पतित्यस्य शरीरतः समुत्पतति मेदिन्यां तत्र मानो महासुरस्वाहा युधे सकदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रिये स्ववज्रेण रक्तबीजमताडयत् स्वाहा कुलुशेनाः तस्या शुभौ शुश्रावशोणितो समुत्तस्तुस्तथो योधाः तद्रूपास्तत्पराक्रमा स्वाहा यावन्तः पतितास्तस्या शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमा स्वाहा ते चापि युधस्तत्र पुरुषा रक्तसम्भवाः
समं मातृभिरत्युग्रशस्त्रपातातिभीषणं स्वाहा पुनश्च वज्रपातेन क्षितमस्य शिरो युधा सहसा पपाह रक्तं पुरुषाः ततो जाता स्वहग्रतस्वाहा स्वहस्रशस्वाहा वैष्णवी समते समरे चैन्यं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं स्वाहा वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्यं तत्प्रमाणैर्महासुरैः स्वाहा शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स्वाहा चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातरः कोपसमाविष्टो रक्तबीजो महासुरस्वाहा कस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पतातयो वै रक्तौघस्तेना संशतशोऽसुरा स्वाहा तैश्चासुरा सुत्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमं स्वाहा तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु स्वाहा मच्छस्त्रपातसम्भूतान् रक्तबिन्दून्महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिता स्वाहा भक्षयन्ती च रणे तदुत्पन्नान् महासुरान् एवमेषः क्षयं दैत्यः क्षीणरक्तो गमिष्यति स्वाहा भक्ष्यमाणास्त्वया चोग्रारचोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं स्वाहा मुखेन काली जगृहे रक्तबीजस्य शोणितो ततो सा वाजघानाधा गदया तत्र चण्डिकां स्वाहा न चास्या वेदनाञ्चक्रे गदा पातोल्पिकामपि तस्याः तस्य देहात्तु बहु शुश्रावशोणितं स्वाहा यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गदायेस्य रक्तपातान् महासुरः स्वाहा ताञ्च घानाद चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिरष्टिभिः स्वाहा जघानरक्तबीजं तं चामुण्डा पीतशोणितं सपपातमहि पृष्ठे शस्त्रसङ्घसमाः स्वाहा नीरक्तष्टमही बाला रक्तबीजो महासुरः ततस्ते हर्षमुतलम् अपापस्तृषा नृपस्वाहा तेषां मातृगणो जातो नृता सुन्मदोद्धत स्वाहा श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी साग्राये परिवाराये स्वाहाये स्वाहाये शक्तिगाये सुजयपुरदेवताये आवे श्री महादेवी महाआहुतं समर्पयामि नमः स्वाहा श्रीजगन्नाथे श्रीमातरमस्तु जय दुर्गे जय दुर्गे जय दुर्गे हर दुर्गे हर दुर्गे हर दुर्गे सत्यास्तं तेजवानस्य कामाः ओं नमश्चण्डिकायै ओं राजोवाच स्वाहा विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजपदाश्रितं स्वाहा भूयश्चेच्छाम्यहं श्रोतं रक्तबीजे निपातिते चकारशुम्भो यत्कर्मा ऋषुम्भश्चातिकोपनस्वाहा राजोवाच ऋषिरुवाच स्वाहा चकारकोपमुतलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे स्वाहा हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोतमुख्यया सुरसेनया स्वाहा कस्याकृतस्तधा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टकुटाः क्रुद्धाः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपटाः क्रुद्धा हतुं देवीमुपाययो स्वाहा आजगाम महावीर्यः शुम्भो विश्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः स्वाहा ततो युद्धमतीवासीत् देव्याः शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिपवर्षतो स्वाहा चिच्छेदास्तान् शरान्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास जाङ्गेषु शस्त्रौघैरसुरेश्वरौ स्वाहा शुम्भो निशितं खड्गं चर्मवादाय सुप्रभम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमं स्वाहा ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमं शुम्भस्याशु जिच्छेद जन्मजाप्यष्टचन्द्रकं स्वाहा छिन्ने चर्मणि खड्गे च शक्तिं जिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां स्वाहा गोपाद्मातो निशुम्भोदाशूलं जग्राहदानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् स्वाहा आविव्यातकधांसोऽपि जिक्षेप च चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता स्वाहा
ततः परशुहस्तन्तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले स्वाहा तस्मिन् निपतिते भूमो निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुमम्बिकां स्वाहा सरधस्तस्तधाच्युक्चैः गृहीतपरमायुधैः भुजैरष्टाभिरतलैर्व्याप्या शेषं बभो नभस्वाहा तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याषद्वञ्जापि धनुषश्चकारातीव दुस्सहं स्वाहा पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना स्वाहा ततः सिंहो महानादैस्त्याजितेभमहामदैः पूरयामास गगनं गान्तधैव दिशो दश स्वाहा अतः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिता स्वाहा अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं यो स्वाहा दुरात्मन्तिष्ठदिष्टेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः स्वाहा शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासानि दस्ता महोल्कया स्वाहा सिंहनादेन शुम्भस्य व्याप्तलोकत्रयान्तरं निर्घातनिस्वनो घोरो जितमानवनीपते स्वाहा शुम्भमुक्तान् सरान् देवी शुम्भस्तत्प्रहितान् सरान् चिच्छेदस्वसरैरुग्रैः शतशोधसहस्रशस्वाहा ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतं स तदाभिहतो भूमौ मूर्छितो निपपातः स्वाहा ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानसरैर्देवीं कालीं केसरणं तथा स्वाहा पुनश्च कृत्वा बाहूनां नीतं धनुजेश्वरः चक्रायुतेन दितितश्चादयामास चण्डिकां स्वाहा ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदता